Om namaste atabalavanmite taraya mahadevaya triyambakaya travarandakaya trikarnikaraya kalakri rudraya nilagandaya mitshinjayaya sarveswaraya tadasubhaya vannaha devaya swaha chandadaram budhalasayanam vartanabam suresham vishwadaram jaganatatam megavannam subhangam Lakshmikantam kamalanayanam yoga vidyanaramyam Vande Vishnu bhavayakaram sarvalokaikanadam Om Vairavaya vidmahe Harihara brahmatmahaya dhimahe Dhamma Durna Darshana Vairava Prachodaya Swaha Om Mahalakshmi cha vidmahe Namatri cha dhimahe Dhamma Mahalakshmi Prachodaya Swaha
प्रजापान पशुपान भवने वेदोत्र मंत्र पुष्पम समर्पयामि भक्पूर नीरांजन समर्पयामि समस्त उपचारान कोरज उपचारान समर्पयामि। मन्द्रहीनम् मन्द्रहीनम् क्रियाहीनम् क्रियाहीनम् भक्तिहीनम् भक्तिहीनम् सुरेश्वरः सुरेश्वरः यत्पूजितम् यत्पूजितम् मया मया देवी देवी देवा देवा परिपूर्णम् परिपूर्णम् तदस्तुते तदस्तुते प्रियन्तम् प्रियन्तम् आवाहितो आवाहितो देवताभ्यः देवताभ्यः मम सर्वकार्य सर्वकार्य अनुकूल्य सिद्ध्यर्थम् सिद्ध्यर्थम् सर्व सर्व तदा दारित्र्यम् दारित्र्यम् निवारणार्थम् निवारणार्थम् सर्व सर्व सङ्गमनिधि सङ्गमनिधि पद्मनिधि पद्मनिधि सर्वनिधि सर्वनिधि लाभ लाभ सिद्ध्यर्थम् सिद्ध्यर्थम् व्यापार लाभ व्यापार लाभ सिद्ध्यर्थम् सिद्ध्यर्थम् देवता देवता परिपूर्ण परिपूर्ण अनुग्रहनन्दो अनुग्रहनन्दो आनन्दकोडि आनन्दकोडि नमस्कार नमस्कार ఆధార విందయో పాదపుష్పం పాదపుష్పం వర్ణపుష్పం వర్ణపుష్పం వార్తనాద పుష్పం వార్తనాద పుష్పం సమర్పయామి సమర్పయామి।